अस्य श्रीं नवग्रदेवतास्तोत्रं दत्तमालामन्त्र श्री द्वादशज्योतिर्लिङ्गं स्तोत्रं पाठशास्त्रजलाभिषेकम् अहं करिष्ये। ॐ जपा कुसुम शङ्काशेभ्य महादुतिं तमोरिन्धरपापद्नं प्रणतोऽस्मि दिवाकरम्। ॐ दधिशङ्खतुषाराभं शिरोदार्णवशम्भवं नमामि शशिनं सोमं शम्भो मुकुटभूषणम् धरणीगर्भशम्भूतं विद्युत्कान्तिसमाप्रभं कुमारं सतिहतं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामं रूपेणावृतिमं बुधं सौम्यं सौम्यो गुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिप्रदं त्रिलोकेशं तं नमामि बृहस्पतिम् हेमकुसुमगुणालाभं द्वितीयानां परमं गुरुं सर्वशास्त्र प्रोक्तारं भार्गवं प्रणमाम्यहम् नीलान्यसमाभासं रविपुत्रं यमाग्रजं छायामादृढसम्भूतं तं नमामि शनैश्वरम् अर्धकार्यमहावीर्यचन्द्रादित्यमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यं बलापुष्पशङ्काशं तारकाग्रहमतकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यम् ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं पूजनीयामहाकालमुकारं ममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वारणस्यातु विश्वेशं त्र्यम्बकं गौतमी तटे हिमालये तु केदारं दुषुणेशं शिवालये एतानि ज्योतिर्लिङ्गानि प्रदोषायं पठिनर् शतजन्मकृतं पापं स्मरणेन विनश्यति।